महे निधीनान्द्वानिधिपतिकुं हवामहे पशो मम आहमजानि गर्भदमा त्वमजासि गर्भदम्मा स्वाहा। अम्बे अम्बे किम्बालिके नमानयति किसना सदुषाशुभद्रिकान् काम्बीलवासिनिम्मा स्वाहा। नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च स्वाहा। ॐ मा श्रीमन्महागणाधिपतये नमः स्वाहा। ॐ लक्ष्मीनारायणाभ्यां नमः स्वाहा। ॐ उमामहेश्वराभ्यां नमः स्वाहा। ॐ वाणीहिरण्यगर्भाभ्यां नमः स्वाहा। ॐ सजीवरन्दराभ्यां नमः स्वाहा। ॐ मातापितृकमलेभ्यो नमः स्वाहा। ॐ इष्टदेवताभ्यो नमः स्वाहा। ॐ कुलदेवताभ्यो नमः स्वाहा। ॐ ग्रामदेवताभ्यो नमः स्वाहा। ॐ स्थानदेवताभ्यो नमः स्वाहा। ॐ वास्तुदेवताभ्यो नमः स्वाहा। ॐ एतत्कर्मधानदेवताभ्यो नमः स्वाहा। ॐ श्रीमन्महागणाधिपतये नमः स्वाहा। ॐ मा सहस्रशीर्षापुरुषः सहस्राक्षः सहस्रपादाशभूमिको सर्वसर्वात्यन्तिकृताङ्गुलं मा स्वाहा। पुरुषैवेदको सर्वं च होतं निजभाव्यं नाहुतामृतुषेदानो जलन्येनातिरोहति स्वाहा। एतावानर्यमहिमातो जायास्य पौरुकः पादोऽयपिवा भूतान् त्रिपादस्यामृतं दिवि स्वाहा। जय श्री बालाई धाम श्री खाटू धाम तस्वीर गौरतलब है कि आज हनुमान जी की भूमि पूजन, हनुमान जी की स्वरूप की स्थापना इस उपलक्ष्य में ये प्राण प्रतिष्ठा प्रोग्राम चल रहा है। जय बाबा, जय बाबा जी ने जय सभी सब समाज की जय बाबा।